दधाति चित्रभानुः यज्ञस्य सुभिते दधातो जीवेम शरदः सवीराः देव्युदगात् पुरस्तात् विश्वरूपाणि प्रतिमोदमानाः प्रजापतिकं हविषा वर्धयन्ति या देवानामुपयातु यज्ञः राजा मृगशीर्षेण आगन्ते शिवन्नक्षत्रं प्रियमस्य धाम ध्यायमानो बहुधा जनेषु वेदः प्रजां यजमाने दधातु नक्षत्रं मृगशीर्षमस्ति प्रियतुं राजन् प्रियतमं प्रियाणाम् सोम हविषा विधेम त्रया रुद्रः प्रथमान एति श्रेष्ठो देवानां पतिरभ्यगानाम् चन्द्रमस्य हविषा विधेम दातुं रीरिषण्मोदवीरान् वत्सस्य परिणो वृणक्तो आत्रा नक्षत्रं जुषतागुं हविर्नः समानौ दुरितानि विश्वा आकशकं सन्नुदतापरातिं कर्णो देव्यलिति स्पृणोतु धर्मसो न पुनरेताञ्जज्ञान कर्णो देवा अभियन्तु सर्वे पुनर्वा हविषाय जामः देवान देव्यलितिरनर्वा विश्वस्य भद्रे जगदप्रतिष्ठा सर्वतो हविषा वर्धयन्ति देवानामप्येतुपाथः बृहस्पतिः प्रथमं जायमानः नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां प्रदनासु जिष्णुः ईशान सर्वाभयन्नो अस्तु पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेनान्वेषो अभयं कृणुता सुवीर्यस्य वदयस्याम सर्वेभ्यो हविरस्तु जुष्टम् आश्रेषायेषामनयन्ति चेतः अन्तरिक्षं पृथिवीं क्षियन्ति येन सर्पा स्वाहवमागमित्थाः लोचने सूर्यस्यापि सर्पाः येन देवी मनसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् एतः सर्पेभ्यो मधुमज्जुहोमि प्रहोतार्पितरो ये मथासो राजवसः सुमृतः सुमृत्याः नक्षत्रे हवमागमिष्ठा स्वराजन्यत्यं प्रयतञ्जुषन्ता विदग्धा येनग्निदग्धा देवलोकं पितरः क्षियन्ति यानिश्च विद्मया गुम्भषणप्रविद्मा तथासु यज्ञगुं सुकृतञ्जुषन्ता फल्गुनी नाम सिद्ध्वा धर्यमन्वरुणविद्वचारो भावयगंसनिकारगं सलीना जीवन्तमुपसंविशेम देवा विश्वा भुवनानि सञ्जिता देवा अनुसर्यन्ति चेतः यमाराजा जगस्तु विश्वा पर्वतेन वृषभालो रवीति श्रेष्ठो देवानां भगवो भगासि फल्गुनीस्तस्य वित्तात् नक्षत्रमजरवं सुवीर्यम् वामनस्त्वमनुपसन्नुदेह दाता भगनि प्रदाता देवी फल्गुनीराविवेश भगस्वेत्तं प्रभवं गमेम यत्र देवैः सधमानं वदेम आयातु देवः सवितोपयातु हिरण्ययेन सुवृता रथेन हस्तकं सुभगं विद्मनावस प्रयच्छन्तं वपुरिं पुण्यवत्स प्रयच्छन्मृतं वसीयः दक्षिणेन प्रतिगृह्णीमहेन ते मध्य सविता विधेया यो नो हस्ताय प्रसवाति यज्ञ नक्षत्रमध्ये ऋषित्वा सुखं ससंयुपति गुणोचमाना प्रेषयन्नमृतान् वद्याविश्च भूतानि विपुंसन् भुवनानि विश्वा ब्रह्मस्पष्टाननुचित्रा विचष्टा नक्षत्रं भोज
ऋता अस्तु मह्यम् नो देवासो अनुजानन्तु कामम् धातरे मनुऋतानि विश्वा अस्मच्छत्रवो यन्तु भीता तदिन्द्राग्ने कृणुतान् तद्विशाखे देवा अनुमदन्तु यज्ञाः अस्तात् पुरस्तादभयन्नो अस्तु क्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपो शत्रो न पबाधमानो अपक्षुधन्नु दधामरागे पूर्णा पश्चादुत पूर्णा पुरस्तात् मन्मद्धनः पौर्णमासीतिकाय देवा अधिसंवसन्तः तमेनागतिह वादयन्ताः सुमच्चायुपतिः सजोषाः पौर्णमास्युदगाच्छोभमानाः आप्याययन्ति दुरितानि विश्वा मृन्दुहार्यजमानाय यज्ञाय स्महव्येयं नमसोपसत्या मित्रम् देवम् मित्रधेयन्नो अस्तु राधानहविषामद्वयन्तः शनम् देवेम शरदः सवीराः नक्षत्रमुदगात् पुरस्तात् अनुराधा सरिति यद्वदन्ति प्रदेति वचधत्ते भयानि विततैरन्तरिक्षे ज्येष्ठामनक्षत्रमेति यस्मिन् वृत्रम् वृत्रतोऽन्येतताना यस्मिन् वयममृतं दुहानाः शङ्करे मधुरितिन्दुरिष्टे गन्धराय वृषभाय कृष्णवे साधाय सहमानाय मीढुषे इन्द्राय ज्येष्ठा मधुमद्दुहानाः पुरम् कृणोतु यजमानाय लोका मूलं प्रजां वीरवतीं विदेया पराक्षेतु निरलतिः पराजा नक्षत्रं वशभिः समर्था अर्भोयान् यजमानाय मह्यम् अहर्नो अद्य सुविदे दधातु नक्षत्रमिति यद्वदन्ति अराचीं वाचान्यजनतिं नुदामि शिवम् प्रजायै शिवमस्तु मह्यम् विद्या आपः पयसा सम्बभूवो या अन्तरिक्ष उत पार्थिवीर्या भासामषाढा अन्यन्ति कामम् तान आपश्यग्रस्यो न भवन्तो याश्च गोप्यायाश्च नाद्याः समुद्रियाः वास्तवैषन्ते ऋतप्रासदेर्याः भासामषाढा मधुभक्षयन्ति तान आपश्यग्रस्यो न भवन्तो नो विश्वे पुनशृण्वन्तु देवाः षाढा अभिसंयन्तु यज्ञम् नक्षत्रं प्रथमां वशभ्यः यजमानाय कल्पता कन्याय पतयः सुपेशतः कर्मगणः सुकृतो वीर्यावती देवान् हविषा वर्धयन्ति काममुपयान्तु यस्मिन् ब्रह्माभ्यजयत् सर्वमेतत् अमुञ्च लोकमिदमुञ्च सर्वम् नक्षत्रमभिजिद्विजित्या कर्णात्महर्मीयमानाय लोकौ ब्रह्मणा सञ्जितेमो नक्षत्रमभिजिद्विजष्टा तस्मिन् वयं प्रजनाः सञ्जयेम देवासो अनुजानन्तु कामम् शृण्वन्ति श्वानामृतस्य गोपाः नामस्या उपशृणो विवाचम् महीं देवीं विष्णुपत्नीमचूर्या प्रणीचे मे नागम् हविषा यजामः मेधा विष्णुरुगायो विचक्रमे महेन्द्रिवम् पृथिवी भर्तरिक्ष श्रोणैः श्रवरिच्छमाना यजमानाय गणपति अष्टौ देवा वसवः सौम्यासः देवी रजराश्रविष्ठा यज्ञं पालान्तु रजसः परस्तात् संवत्सरेण ममृतस्य स्वस्ति यज्ञः पान्तु वसवः पुरस्तात् दक्षिणतोऽभियन्तु श्रविष्ठा
अभिसंविशामा आराध्य रघशकुं सागन्ग तस्य राजा मरणोऽधिराजः क्षत्राणागं शतभिषक्वदत्तः देवेभ्यः कृणोतो दीर्घमायुः शतकं सहस्राभेषजानि धत्तः तन्नो राजा मरण उपयातु तन्नो विश्वे अभिसंयन्तु देवाः नक्षत्रं शतभिषज्जुषाणा दीर्घमायुः प्रतिरद्भेषजानि एकपादुकगात् पुरस्तात् भूतानि प्रतिमोदमानः स्य देवा प्रथमयन्ति सर्वे खवलासो अमृतस्य गोपाः जायमानः समिधान उग्रः आन्तरिक्षमर्हत कन्या सौर्यं देवमशभेकपादा खवलासो अनुयन्ति सर्वे पत्न्यः प्रथमानमेति देवानामुदमानुषाणाम् ब्राह्मणाः सोमपाः सोम्यासः खवलासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्म देवाः खवलासरिक्रियान् वदन्ति ते बुद्धियं परिषज्जज्ञस्तुवन्तः रक्षन्ति नमसो वसत्या ऊषानेवत्यन्वेति पन्था शिवदे पशुपा भाजमस्त्यो हत्या प्रयतादुषाणा शुक्रान् पशान् रक्षतु देवतीवः अन्तकं रक्षन्तो बहुधा विरूप दक्षिणामश्मयुजोपयाता नक्षत्रं हविषा यजन्तो यो देवानां विषयो हव्यबाहौ यो नक्षत्रं युजुषाणोपयाता आत्मानं भरणे भरन्तो योगस्य राजा महतो महान् हि यस्मिन् नक्षत्रे यमनेति राजा तस्य चित्रगं हविषा युजामा निवेशनीयत्ते देवा अदधुः भवति जायमानो यमादित्या मुंशुमाप्याययन्ति ये निरोपे समनसा संययन्ति समानन्दन्तं परिदातनात् विभो प्रभो अनुभो विश्वतो हुवे नो नक्षत्रे हवमागमेत अयं देवी ब्रह्मणा संविधानाः सो देववीतिं दधानाः रात्रे हविषा वर्धयन्तः आत्मानमतिमुक्त्यागमेम यद्युवदिष्यायति गच्छन्ति दुहिता दिवः मही वृणके चक्षुषा निष्कृणोति सूनरी सचते सूर्यः बुद्ध्यन्नक्षत्रमर्चिमत् अमेतशाम्यसि सूर्यस्य च भक्तेन गमेमहे नक्षत्रमर्चिमत् भानुमत्तेन उच्चरत् यज्ञविहारमत् नक्षत्राय देवाय इन्द्रायेन्दुगुं हवामहे सविता सुवत्सने पितां वीरमत्कमम् चित्राय न पुरुष्यतु महीमूषु मातरम् इदं विष्णुः प्रदद्विष्णुः जन्मोद्धा भुवः ज्ञानुमतिलन्वितनुमते व्यवाहव्यस्मिष्टामयता देवानागस्यामिति एतमत्नये कृत्तिकाभ्यः परो नाशमष्टाकपालन्निरमपते वै सोन्नादो देवानामभवत् अग्रत्वै देवानामन्नादः हवा अग्निर्देवानामन्नादः देवगणः
वर्तते प्रियेण गच्छते येन हविषा यजते पूजेन देवं वेद स्वात्मजुहोति ज्ञानये स्वाहा रोहिण्यै स्वाहा प्राणवानायै स्वाहा प्रजाभ्यः स्वाहेति सोमोमा अगामयत वरधेनागो राज्यमभिषजेयमिति एतमं सोमायमिद शीर्षाय श्यामाकञ्चरं मयसि निरवमत् ततो वै स ओषधेनागो राज्यमभ्यजयते समानानाहं हवै राज्यमभिजयति एतेन हविषा यजते पूजेन देवं वेद स्वात्मजुहोति सोमाय स्वाहा मिद शीर्षाय स्वाहा प्रजाभ्यः स्वाहौषधेभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहेति रुद्रोवाकामयत स्यामिति एतको रुद्राजात्रादि पर्यङ्कवज्जरं पयसि निरवपत् ततो वै समशुमान भवत् अशुभाग हवै भवति एतेन हविषा युजते यौषेण देवं वेद स्वात्मजुहोति स्वाय स्वाहा द्वारे स्वाहा भगवानायै स्वाहा पशुभ्यः स्वाहेति रक्षावा यमलोकदासे आगामयत ओषधेभिर्वनस्पतिभिः प्रजाये जेति देवयज्ञै पुनर्वसुभ्यां जलं निरवपत् यमोषधेभिर्वनस्पतिभिः प्राजायत जायते हवै प्रजया पशुभिः एतेन हविषा यजते पूजेन देवं वेद स्वात्मजुहोति स्वाहा पुनर्वसुभ्यां स्वाहा भूर्भुवः स्वाहा प्रजाये स्वाहेति बृहस्पतिर्वावरामयत ब्रह्मवत्रसे स्यामिति एतं बृहस्पतये किश्यायनैवारज्जलं वयसि निरवपत् ततो वै स ब्रह्मवत्रस्य भवते राक्षसी हमै भवति एतेन हविषा यजते देवं वेद स्वात्मजुहोति बृहस्पतये स्वाहा किश्याय स्वाहा ब्रह्मवत्रसाय स्वाहेति देवासुराः संयत्ता आसन् देवाः सर्पेभ्यः श्रेषाभ्यः आच्येकदम्भं निरवपन् देवताभिरेव देवताभिरुपानयन् एताभिर्भवै देवताभिर्विशन्तं भ्रातव्यमुपनयति एतेन हविषा युजते योषेण देवं वेद स्वात्मजुहोति सर्वेभ्यः स्वाहा श्रेषाभ्यः स्वाहा शिशुकेभ्यः स्वाहेति इतरो मा अकामयन्त लोकविद्वयामेति एनं विदभ्यो मखाभ्यः पुरोण शत्रपालन्निरवपन् वैते विदुर्लोक आध्ववन् विदुर्लोके हवारुद्धोति एतेन हविषा युजते यौषेण देवं वेद स्वात्मजुहोति विदुर्भ्यः स्वाहा मखाभ्यः स्वाहा गदाभ्यः स्वाहा गदाभ्यः स्वाहा रुन्धनेभ्यः स्वाहेति यमावाहयामयत स्वान् स्यामिति एकवर्यम्ने फल्गुनेभ्यां शरं निरवपत् ततो वै स पशुमान् भवते हवै भवति एतेन हविषा यजते देवं वेद स्वात्मजुहोति स्वाहा फल्गुनेभ्यां स्वाहा अशुभ्यः स्वाहेति भगवाहयामयत भवेश्वेत्थे देवानागत्यामिति एतं भगाय फल्गुनेभ्यां शरं निरवपत् ततो वै स भगेश्वेत्थे देवानामभवत् हरे हवै श्रेष्ठे समानानां भवति एतेन हविषा यजते येन देवं वेद स्वात्मजुहोति भगाय स्वाहा फल्गुनेभ्यां स्वाहा पवित्राय स्वाहेति गावागामयत देवादधीरन् स्वामिति एतको सवित्रे हस्ताय पुराणाशद्वादशकपालन्निरवपनाशो नात्रेहेण वै तस्मै श्रद्ध
स्वाहा हस्ताय स्वाहा जगते स्वाहा प्रणते स्वाहा प्रयच्छते स्वाहा परिव्यर्थते स्वाहेति स्वाहागामयता प्रजां विद्येते एतत्पष्टे चित्रायै पुरोडाशपष्टाय कालं निरवमत् वै सचित्रं प्रजामविन्दता भवै प्रजां विन्दते एतेन हविषा विदते योगेन देवं वेद स्वात्मजुहाने स्वाहा चित्रायै स्वाहा चैत्राय स्वाहा प्रजायै स्वाहेति आयुर्वागामयता येषु लोकेष्वभिजये जमिति एतद्वायवे निष्ठायै कृष्टे युद्धं मया निरवमत् वै सकामचारभेषु लोकेष्वभ्यजयत कामचारकं भवा एषु लोकेष्वभिनयति एतेन हविषा यजते योगेन देवं वेद स्वात्मजुहाने आयुर्वे स्वाहा निष्ठायै स्वाहा कामचाराय स्वाहा भिजित्ये स्वाहेति राज्ञी वामकामये देवानामभितये वेति वागेतमिन्द्राग्निभ्यां विशाखाभ्यां पुराणाशु मेघादशकपालं निरवमता देवानामभ्यजयता श्रीष्ठगं हवै समानानामभिजयति एतेन हविषा यजते योगेन देवं वेद स्वात्मजुहाने याज्ञिभ्यां स्वाहा विशाखाभ्यां स्वाहा ध्याय स्वाहा भिजित्ये स्वाहेति एतत्पौर्णमास्या आज्यन्निर्वपति नामो वै पौर्णमासी नाम आज्यं कामेनैव कामको समर्थयति कंसकाम उपनमति येन कामेन यजते स्वात्मजुहोति आस्ये स्वाहा कामाय स्वाहा गच्छेत् स्वाहेति योगाकामयता अधेयमेषु लोकेष्वभिजये जमिति एतं मित्रायानो राधेभ्यश्चरं निरवपत् वै समिद्धेयमेषु लोकेष्वभ्यजयत रथेयकं भवानेषु लोके प्रभिजयति एतेन हविषा यजते देवं वेद स्वात्मजुहोति स्वाहा नो राधेभ्य स्वाहा अधेयाय स्वाहा भिजित्ये स्वाहेति योगाकामयता एध्यं देवानामभिजये जमिति एकमिन्द्राय ज्येष्ठायै पुरोडाशमेकादशकपालग्निरवमन्महाव्रीहीणा ततो वै सच्चेत्यं देवानामभ्यजयत ज्येष्ठगं हवै समानानामभिजयति एतेन हविषा यजते योगेन देवं वेद स्वात्मजुहोति स्वाहा ज्येष्ठायै स्वाहा ज्येष्ठाय स्वाहा भिजित्ये स्वाहेति नामनिर्वाहकामयता विन्दयते प्रजापतये मूलाय चरं निरवमत् ततो वै समूलं प्रजामविन्दता मूलकं हवै प्रजां विन्दते एतेन हविषा यजते योगेन देवं वेद स्वात्मजुहोति प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहेति आपो वा अगामयन्ता या एतमध्याषाढाभ्यश्चरं निरवमन् वै ताः समुद्रं काममभ्यजयत् समुद्रं हवै काममभिजयति एतेन हविषा यजते योगेन देवं वेद स्वात्मजुहोति स्वाहा षाढाभ्य स्वाहा शुक्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहेति ये वै देवाः कामयन्ता जयेमेति एतं विश्वेभ्यो देवेभ्यो नानाभ्यश्चरन् निरवपन् वैतेन पचय्यमजयन् अनवजय्यको हवै जयते एतेन हविषायजते यमुजेन देवं वेद स्वात्मजुहोति विश्वेभ्यो देवेभ्यः स्वाहा साधाभ्यः स्वाहा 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 जित्यै स्वाहेति
ब्रह्मलोकमभ्यजयते एतेन हविषा युजते स्वाहा भिजिते स्वाहा स्वाहा भिजित्यै स्वाहेति कृष्णानलं शृङ्गीर विष्णवे श्रोणायै पुराणायन्त्रिकपालन्यवपते कीर्तिरागच्छते कीर्तिरागच्छति देवं वेद स्वाहा श्रोणायै स्वाहा श्रुताय स्वाहेति स्वाहाकामयन्ता देवतानां परियामेति श्रेष्ठाभ्यः पुराणायमष्टाकपालन्निरवपन् अग्रगोप्रमै समानानां पर्येण हविषा युजते देवं वेद स्वाहा श्रेष्ठाभ्यः स्वाहा शिथिला भवते एतेन हविषा युजते स्वाहा शतभिरजे स्वाहा स्वाहेति एकपादकामयता तेजस्वी ब्रह्मवर्चसी एकपदे प्रोष्ठपदेभ्यश्चरन्निरवपते तेजस्वी हवै ब्रह्मवर्चसी भवति एतेन हविषा युजते देवं वेद सात्वजुहोति एकपदे स्वाहा प्रोष्ठपदेभ्यः स्वाहा स्वाहा ब्रह्मवर्चसाय स्वाहेति वै बुद्ध्रिया कामयता हये बुद्ध्रियाय प्रोष्ठपदेभ्यः पुराणाय भूमिकपालन्निरवपते भवै प्रतिष्ठां विन्दते देवं वेद बुद्ध्रियाय स्वाहा प्रोष्ठपदेभ्यः स्वाहा देवं वेद स्वाहा रेवत्यै स्वाहा अश्विभ्यामश्वयुभ्यां पुराणाशक्तिकपालन्निरवपता नस्ते हवा अवधिरो भवति देवं वेद स्वाहा श्वयुभ्यां स्वाहा उपनमति
सायेतन्त्रमुसे प्रदेशस्यारे परोडानं पञ्चदशकपालन्निरमपद साहायानानद्धमासान् मासानुदों संवत्सरमाप्त्वा चन्द्रमहस्तायज्ञगोसलोकतामाप्नोत् होरात्राणि हवार्धमासान् मासानुदों संवत्सरमाप्त्वा चन्द्रमहस्तायज्ञगोसलोकतामाप्नोति देवेन हविषा यजते यमुचैन देवं वेद स्वाहा प्रवेदस्यायै स्वाहा होरात्रेभ्यः स्वाहा आर्धमासेभ्यः स्वाहा सराय स्वाहेति होरात्रे उच्ये महीना Yeah.
सरस्वती विद्याः गोत्रकं विपयः सम्भरन्ति यस्माद्याः प्रजान्ति आमस्तेन ईशतमादशकं स इत्याह भुक्त्यै तस्य हेतुः परिवावृणत्वित्याः या देवैनाश्रायते श्रीमोपदोद्यानभक्तिरित्याह या एवास्मिन् भक्तिः करोति भगवानस्य वशान् आहीत्याह शोणाङ्गो विधाय अनघः सारयति प्रवादाय तस्मात् गर्भात् प्रजानामप्रपादुकाः परिदधाति उपरि महितु भर्गो लोकः वर्गस्य लोकस्य तमस्यै प्राणोस्य
विस्वाहा स्वाहा विप्राण प्राणो विस्वाहा प्राणविदे प्राणः स्वाहा स्वाहा च विस्वाहा मित्रावरुणयो स्वाहा च विस्वाहा मित्रावरुणयो मित्रावरुणयो स्वाहा स्वाहा मित्रावरुणयो प्राण प्राणो मित्रावरुणयो स्वाहा स्वाहा मित्रावरुणयो प्राणः मित्रावरुणयो प्राण प्राणो मित्रावरुणयो प्राणो स्य प्राणो मित्रावरुणयो प्राणोऽपि प्राणः